स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः श्रीकृष्णाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तु भूतपिशाचाः ये देवं बालकाः एतेषां विरोधिनां ब्रह्मकर्मसमारभे हेतुं ओम भोः ओम भुवः ओम सुवः ओम महः ओम जनाः ओम तपः ओम दत्यं मूलसदृते एन्यं भर्गो देवस्य धीमहि धियो योनः प्रचोदयात् मम भोज्योतिरसमृतं ब्रह्म पूर्वस्वरं वस्ति श्री सार्वजनिकमित्रे दक्षिणायन महापञ्चकाले कार्तिकमासे शुभपक्षे शुभदितो शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषणविशिष्टायां यजमान् श्रीमतः गोत्रश्रामस्य गौतमगोत्रस्य भोग्यभुजङ्गमणिरामाचार्याणां जिष्यतः कुटुम्बानां कश्यपतिगोत्रस्य दुर्गफणिकुमार शर्माणां जिष्यतः कुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौणां जिष्यतः कुटुम्बानां चरकुणगोत्रस्य महिपालरेड्डिनां जिष्यतः कुटुम्बानां कुडकलगोत्रस्य लक्ष्मणां जिष्यतः कुटुम्बानां ब्रह्मर्षिगोत्रस्य अमरदीपनां जिष्यतः कुटुम्बानां चाणक्यगोत्रस्य श्रीशैलनां जिष्य विजयलक्ष्मीनां जिष्य श्रीकाणां जिष्य अनुषाणां जिष्य वर्णिकानां जिष्य श्रीनाथां जिष्य सर्वन्तीनां सहस्रां जिष्यतः कुटुम्बानां सुपर्णसगोत्रस्य चन्द्रमूर्तीनां जिष्य उत्तराषाढनक्षत्रः वैशालिनां जिष्य अश्विनीनक्षत्रः सह कुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजूनां जिष्य सीतानां जिष्य ऋत्विकानां जिष्य आयरक्षितानां जिष्य सह कुटुम्बानां मुक्कुनीलगोत्रस्य अशोक्यदानां जिष्य रूपालिनां जिष्य कौशिकनां जिष्य दोराल्नां जिष्य सह कुटुम्बानां वसिष्ठमहर्षिगोत्रस्य सायुजनेशां जिष्य श्रावणीनां जिष्य श्रीहारनां जिष्य सह कुटुम्बानां कश्यपगोत्रस्य अम्बकेश्वरीनां जिष्य सोनीनां जिष्य विकासनां जिष्य अभिषेकनां जिष्य सह कुटुम्बानां दक्षिणमहामुनिगोत्रस्य शङ्करनां जिष्य लक्ष्मीदेवीनां जिष्य मनोहरनां जिष्य वानतेजानां जिष्य मिहिरानां जिष्य गौतमनां जिष्य सह कुटुम्बानां मातृगोत्रस्य सूर्यनारायणमूर्तीनां जिष्य करुणाश्रीनां जिष्य सह कुटुम्बानां आत्रे गौतमसगोत्रस्य राजशेखर शर्माणां जिष्य श्रीलक्ष्मीनां जिष्य साईकिरण शर्माणां जिष्य प्रियङ्कानां जिष्य आयुष्मान् भवानां जिष्य सह कुटुम्बानां ऐडिबालगोत्रस्य बाबुराणां जिष्य शिवकुमारीणां जिष्य कृष्णकिरणां जिष्य विनय कार्तिकेयनां च दीप्तिमालिनां जिष्य कियानां जिष्य रोहितानां जिष्य सह कुटुम्बानां पालवडगोत्रस्य वेङ्कटरमणारेड्डिनां जिष्य श्रीदेवीनां जिष्य साईमनस्विनां जिष्य साई मनोहरनां जिष्य सह कुटुम्बानां गौतमसगोत्रस्य पट्टाभिरामाचार्याणां जिष्य वरुणनक्षत्रं मधुनां जिष्य पूर्वाषाढनक्षत्रः सह कुटुम्बानां भार्गवसगोत्रस्य रविचन्द्राणां जिष्य श्लेषनक्षत्रः राम अनिलानां च विशाखनक्षत्रः सह कुटुम्बानां मातृगोत्रस्य एवं गम्भीरां चतुर्दशनक्षत्रः लक्ष्मीविद्यानां च पुष्पानक्षत्रः लक्ष्मीवृत्तिनक्षत्रः सह कुटुम्बानां जगदावरणगोत्रस्य वेङ्कटरमणमूर्तीनां जिष्य अरुणानां जिष्य फल्गुनीनां जिष्य सह कुटुम्बानां रामानुजगोत्रस्य संदीपनां जिष्य श्रावणीनां जिष्य श्रेयान् साईनां जिष्य सह कुटुम्बानां उप्पनेलगोत्रस्य शिवशङ्कररेड्डिनां जिष्य ज्योष्ठानां जिष्य साईष्ठानां जिष्य अभिनवानां जिष्य सह कुटुम्बानां सनातनगोत्रस्य किशन्नां जिष्य उमादेवीनां जिष्य सत्यप्रकाशां चैतन्यानां सह कुटुम्बानां कौण्डिन्यगोत्रस्य प्रतापनां जिष्य लक्ष्मीनां च राघवानां सतीष्णां जिष्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य शशाङ्कानां जिष्य रम्यानां च बालसुदेवीनां च हेतुबलश्रीणां जिष्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य बालऋत्विकानां जिष्य तनूरीणां जिष्य हरिदासकृतीनां च हरित्रिकार्तिकानां जिष्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य पल्लवीनां जिष्य शम्भुकानन्दां जिष्य शताद्रत्नां जिष्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य प्रदीपनां च पद्मावतीनां चन्द्रनां जिष्य वसन्तीनां च बालामहेश्वरां जिष्य सह कुटुम्बानां पालवलगोत्रस्य महेन्द्ररेड्डिनां जिष्य गीतानां च ऋषिकरेड्डिनां सह कुटुम्बानां धनादनगोत्रस्य अशोकचार्याणां च लक्ष्मीबाईनां सन्तोषकुमाराणां च रामदूतानां च कार्तिकेयानां च भानुकीनां स्वातीनां च सह कुटुम्बानां वसिष्ठमहर्षिगोत्रस्य किरणकुमाराणां च प्रियङ्कानां च इक्षानां च जयरामानां च सह कुटुम्बानां राजगोत्रस्य रमादासानां च रेणुकादेवीनां च लावण्यचिरञ्जीवानां सह कुटुम्बानां चैवकुणवल्लभगोत्रस्य वेणुगोपालरेड्डिनां च उमादेवीनां च हर्षवर्धनरेड्डिनां च हरिवर्धनरेड्डिनां च सह कुटुम्बानां
अन्यगोत्रस्य सुरेशं संजनानां स्फूर्तिनां सन्नीक्षां च प्रभाकरां च लक्ष्मीनां सतीशां सागुणमानां शिवगोत्रस्य गणेशनां च गीतानां च गायत्रीनां च दाक्षिणां सहगुणमानां सत्यनारायणानां चन्द्रकानां चन्द्रकानां च नवीनकुमारां च सुनीतानां च धार्ष्णां च लक्ष्मीनां सागुणमानां शिवगोत्रस्य श्रीनिवासनां च मंजुलानां च साईकृष्णानां च अखिलानां सहकुटुम्बानां च सबरचोरस्य निखिलनां च अनुजानां च रियानां च सहकुटुम्बानां नित्यं पेडगोत्रस्य सरोजिनीबाईनां च भाग्यानां च श्रीनिवासनां च कवितानां च सिद्धार्थां च सहस्राणां च सहकुटुम्बानां च महाराजगोत्रस्य इंदिरानां च मोहन शिवकुमारानां च श्रुतीनां च अभिषेकानां च सहकुटुम्बानां अक्षतगोत्रस्य भानुशंकर नायडूनां च अनीता नायडूनां च रवि आर नायडूनां च अनीशा नायडूनां च सहकुटुम्बानां शिवगोत्रस्य शंकरानां च चैवल्यानां च ओंकारां च जीवानां च सहकुटुम्बानां शिवगोत्रस्य शंकरयानां च पद्मावतीनां च सहकुटुम्बानां शिवगोत्रस्य गंगाधरानां च माधवीनां च सावित्र्यानां च सहकुटुम्बानां चंद्रगोत्रस्य संतोषकुमारां च रवीन्द्रनां च वेंकटरमणां च सहकुटुम्बानां पार्थिवगोत्रस्य प्रभादेवीनां च अमश्वदेवनां च नीलजनां च सत्यनां च राजानां च सहकुटुम्बानां पडिकचलगोत्रस्य राघवेन्द्राणां च संध्यानां च सायुज्यनां च श्रीवत्सां च सहकुटुम्बानां जलकरगोत्रस्य जीलकरगोत्रस्य भुवनकुमारां च पद्मावती किरणमयी सान्वीनां च सहकुटुम्बानां पालकुलगोत्रस्य प्रदीप पणिकं च करुणानां च कर्णिकानां सहकुटुम्बानां मेरुट्टुगोत्रस्य वेंकटरावनां च मूलानक्षत्र लक्ष्मीनां स्वातिनक्षत्र सहकुटुम्बानां विप्लवगोत्रस्य पवनकुमार अप्पारावनां च उत्तराषाढनक्षत्र अखिलानां च अश्विनक्षत्र नेत्राणां च पुनर्वसनक्षत्र सहकुटुम्बानां विप्लवगोत्रस्य विराजगोपाल अप्पारावनां ऋतभिषानक्षत्रः अलेख्यानां च श्रवणनक्षत्र समन्वयनां च उत्तराषाढनक्षत्र सहकुटुम्बानां मेन्नोलगोत्रस्य वेंकटसुब्बारेड्डिनां च संजीवकुमारं च बालकुण्डरेड्डिनां सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतानां शिवानां च अभिनिधानां चरितानां सहकुटुम्बानां मार्कण्डेय ऋषिगोत्रस्य राममोहन दामनां च रेणुकानां च साईकृष्णानां च प्रीतीनां सहकुटुम्बानां शबरिगोत्रस्य महेशानां च विजयलक्ष्मीनां च विनयकुमार च दिशानां च तन्विशानां सहकुटुम्बानां यालकुलगोत्रस्य मोहन रेड्डिनां च वाणिनां च ऋषिकेश रेड्डिनां सहकुटुम्बानां गीतलगोत्रस्य राकेशनां सहकुटुम्बानां जनकुलगोत्रस्य नरेशनां च नागरानां च मनीषानां च कार्तिकनां च मन्वितानां च मनम्मानां सहकुटुम्बानां विभ्रशत्रुगोत्रस्य विकासनां च पावनां च लक्ष्मीशानां च वैभवानां सहकुटुम्बानां सूर्यकुलगोत्रस्य राजेन्द्रनां च सुरेखानां शिवरामकृष्णं प्रसन्नं च बालाजीप्रसादी कलावतीनां सहकुटुम्बानां धनञ्जयगोत्रस्य वीरवेंकट सत्यनारायणवर्मणां च वाणिनां च सृजनवर्मणां च लक्ष्मीश्रुतीनां च अय्यानां च सहकुटुम्बानां वसिष्ठगोत्रस्य वेंकटसोमराजूनां च शिल्पानां च दियानां च अर्जुनां च सहकुटुम्बानां यडुगोत्रस्य रवीन्द्रनाथ रेड्डिनां च सुभाषिणां च निहारिका रेड्डिनां च कार्तिका रेड्डिनां च रामसुब्बा रेड्डिनां च नागलक्ष्मीनां च सहकुटुम्बानां पंटलगोत्रस्य श्रीनिवास रेड्डिनां च स्वातिनां च आशिष रेड्डिनां च रहितराणां च नितीश रेड्डिनां च सहकुटुम्बानां कौंडर्यशिवगोत्रस्य श्रीशैलानां च सवितानां च सूरजनां च सहकुटुम्बानां कश्यपऋषिगोत्रस्य अनुजनां च अभिषानां च सहकुटुम्बानां च कपिलगोत्रस्य प्रवीणकुमारां च उमानां च ऋत्विकानां च मानसीनां च सहकुटुम्बानां कपिलगोत्रस्य धनञ्जयनां च विजयलक्ष्मीनां च चिरञ्जीविनां च कलावतीनां च सहकुटुम्बानां परकलगोत्रस्य वेंकटेशानां च प्रशान्तीनां च अभिनवानां च अविनाशानां च सहकुटुम्बानां नवीजगोत्रस्य रविकुमारां च सुधा पूर्णिमानां च रुद्रा श्रीरां च जाह्नवीनां च कुसुमानां सहकुटुम्बानां श्रीगोत्रस्य राजेन्द्रनां च निर्मलानां च नितीशानां च प्रणीशानां च सहकुटुम्बानां पशुपुनर्गोत्रस्य वेंकटरमणां च रजनीकृष्णानां च साहित्यजनां सहकुटुम्बानां महेशगोत्रस्य विजयकान्तां च संगीतानां संगीतानां च कृतिकानां च सुरेखानां सहकुटुम्बानां कश्यपगोत्रस्य लक्ष्मीकुमारां सतीशां च दुर्गा ललितानां सहकुटुम्बानां चरुगुणगोत्रस्य नृसिंहरेड्डिनां च कल्पनारेड्डिनां च मणिशरण्य रेड्डिनां च कृष्णारेड्डिनां च प्रमीलारेड्डिनां सहकुटुम्बानां पुरसलगोत्रस्य अभिषेकानां च रेणुकानां च चित्रिणां च रेयांशां सहकुटुम्बानां पाण्डुरगोत्रस्य दशरथनां च चन्द्रकलानां च राजेशानां च अर्चनां च हेतिका इष्टवीनां च महितानां सहकुटुम्बानां पापेलगोत्रस्य वेंकटरमणां च यामिनी सुन्दरां च लोकेश मणिमहानां च जयेश रमणां सहकुटुम्बानां भारतगोत्रस्य लक्ष्मणां च उमानां च विनायकानां च सहकुटुम्बानां गौरमिल्लगोत्रस्य परशुरामरेड्डिनां च संगीतानां च भजनानां च
సుజాతానందిస్య శాలినీనందిస్య గీతానందిస్య విఘ్నేశ్వరనందిస్య సహకుటుంబానం మరిచెట్ల గోత్రస్య ప్రవీణ్ కుమార్నందిస్య అని దుర్గాదేవినందిస్య కీర్తన్ వెంకట్రాంజయనందిస్య కీర్తినందిస్య సహకుటుంబానం వెనుకల గోత్రస్య శ్రీనివాసనందిస్య శ్రీజానందిస్య వరుణదేనందిస్య మతేశనందిస్య పద్మావతినందిస్య సహకుటుంబానం మార్కండేయ గోత్రస్య శ్రీకాంతంచ మహేశ్వరం దక్షిణం సారష్ణం సహకుటుంబానం జరుగుతున్న గోత్రస్య నరసింహారెడ్డి సోమారెడ్డి నిఖిల్ రెడ్డి నితీష్ రెడ్డి సహకుటుంబానం జోలు గోత్రస్య విశ్వనాథ్ ప్రతాప్ పేదన సృజనంత శ్రేయాంశ నితీక్షణం సహకుటుంబానం పసిరెడ్డి గోత్రస్య అశోక్ కుమార్ నందిస్య హరీష్ నందిస్య విక్టోరియా నందిస్య సునీత నందిస్య సహకుటుంబానం బాలకృష్ణ పాండవ గోత్రస్య బాలకృష్ణ నందిస్య మందిరా నందిస్య నీలద నందిస్య జయశ్రీ నందిస్య దేవాంత నందిస్య సహకుటుంబానం వడగల శివ సత్యవతి దేవి నందిస్య ఫణికుమార్ నందిస్య దేవాది నందిస్య నందిస్య అర్జున్ నందిస్య పారిచారి నందిస్య ఈశ్వర నందిస్య శ్రీరామ్ నందిస్య గోత్రస్య దయానంద యాదవ్ నందిస్య వరలక్ష్మి నందిస్య వాణిజ్య నందిస్య నాగరాజ యాదవ్ నందిస్య రాజమనం పూలమాల గోత్రస్య రోషన్ నందిస్య ఇందు నందిస్య అక్షిత నందిస్య నిష్ఠానం సహకుటుంబనం కన్నగుల గోత్రస్య సాయి కిరణ్ నందిస్య ప్రతిభా నందిస్య షణ్ముఖానంద నందిస్య సహకుటుంబనం కౌశల్ నందిస్య గోత్రస్య సాయిబాబా నందిస్య విజయపట్న నందిస్య ఐశ్వర్యానందిస్య హేమానందిస్య కిషోర్నందిస్య సహకుటుంబనం రెడ్డిన గోత్రస్య అమిత్ రెడ్డి నందిస్య రమ్యానందిస్య హంతికానందిస్య సహకుటుంబనం అనంతపుల గోత్రస్య రాధ లింగనందిస్య చంద్రకానంద కిషోర్నంద సంగీతానంద నవీనంద ప్రకానంద హరిచరణంద వరుణంద విశ్వజిత్యానంద శ్రీమన్నారాయణ సహకుటుంబనం పాలకాయ గోత్రస్య కోటయ్య నందిస్య అర్జునందిస్య నాగభైషణందిస్య సింధునందిస్య ప్రద్యునందిస్య సహకుటుంబనం జంపల గోత్రస్య జగదీశ్వర రెడ్డి నందిస్య రాధికానంద పవిత్రనంద శాస్త్రం సహకుటుంబం జనకుల గోత్రస్య సీత రామానంద మారినంత నాగ జితేంద్ర సహకుటుంబనం కొండ గోత్రస్య రాహుల్ నందిస్య పరమేశ్వరం నిశితాంత నిష్ఠానంద నగేశంత పూర్ణిమన సహకుటుంబం జటిబాల గోత్రస్య వెంకట నాగ సురేష్ నందిస్య ప్రభా దేవినంద సాయిశానంత లక్ష్మీ రాశినం సహకుటుంబం జడిబాల గోత్రస్య మణికంఠనంద సాయిహిదన సాహిత్యం సహకుటుంబం గౌడ గోత్రస్య రామకృష్ణ గౌడ నందిస్య అన్నపూర్ణ నందిస్య శరణ్ నందిస్య స్నేహ నందిస్య వెంకట నందిస్య సహకుటుంబానం दामर्ल गोत्रस्य रमणानंदिस्य लक्ष्मीनंदिस्य सहकुటుంబనం పూర్ణస్య గోత్రస్య విమదానందిस्य సహకుటుంబనం మురకల గోత్రస్య కృష్ణానందిस्य రజనీ కుమారనందిस्य సాయి కుమారనందిस्य సాయి వైష్ణవనందిस्य సహకుటుంబనం సుబ్రహ్మణ్యనందిस्य రాజలక్ష్మీనందిस्य సహకుటుంబనం పశువుల గోత్రస్య విశ్వనాథనందిस्य స్వరూపానందిस्य ప్రేమనందిस्य స్వప్నానంద నాగచంద్రనందిस्य నితినందిस्य సహకుటుంబనం जमदग्नि गोत्रस्य शंकरनंदिस्य शोभानंदिस्य शिवकुमारनंदिस्य राधिकानंदिस्य गायत्रीनंदिस्य महेशनंदिस्य प्रियानंदिस्य सहकुటుంబనం बसवनेला गोत्रस्य नरसिंहरावनंदिस्य लतेश्वरीनंदिस्य नागश्रीनंदिस्य सूर्यश्रीनंदिस्य सहकुటుంబనం सौरसेन गोत्रस्य मनोचारिनंदिस्य सुजातानंदिस्य कृष्णनंदिस्य बालाजी वेंकटनंदिस्य सहकुటుంబనం पूषल गोत्रस्य नृसिंहानंदिस्य विजयलक्ष्मीनंदिस्य चंद्रशेखरनंदिस्य लता गीताश्री लतानंदिस्य गीताश्रीनंदिस्य राजूनंदिस्य चंद्रहासिनीनंदिस्य सहकुటుంబనంदिस्य गोत्रस्य हरिशंकरनंदिस्य हारिकानंदिस्य नैतिकनंदिस्य मधुमतीनंदिस्य सहकुటుంబనం मादल्ल गोत्रस्य भास्करनंदिस्य लक्ष्मीनंदिस्य नीरजनंदिस्य गिरीशनंदिस्य सहकुటుంబనం बालकुल गोत्रस्य कृष्णारेड्डिनंदिस्य उमानंदिस्य साईप्रीतन रेड्डिनंदिस्य सहकुటుంబనం मेरकिनेरल गोत्रस्य शरद चंद्र रेड्डिनंदिस्य सुप्रियानंदिस्य भगवान रेड्डिनंदिस्य शोभानंदिस्य सहकुటుంబనం कुर्जनोल गोत्रस्य हर्षवर्धन रेड्डिनंदिस्य मंजनंदिस्य नरसिंहारेड्डिनंदिस्य इनुमतीनंदिस्य सहकुటుంబనం भोजनकुल गोत्रस्य वरप्रसादनंदिस्य नागराजनंदिस्य विकासनंदिस्य विनयनंदिस्य सहकुటుంబనం मूलकुल गोत्रस्य नवीन कुमारनंदिस्य विकितानंदिस्य सहकुటుంబనం चंद्रपाल गोत्रस्य हरिप्रसाद रेड्डिनंदिस्य ज्योतिनंदिस्य जितेंद्र प्रसाद रेड्डिनंदिस्य विनीत प्रसाद रेड्डिनंदिस्य सहकुటుంబనం नागल गोत्रस्य भानुमूर्तिनंदिस्य श्रवण नक्षत्र पुष्पराधनंदिस्य हस्त नक्षत्र रविकुमार स्वाति नक्षत्र सहकुటుంబనం नागेश्वर गोत्रस्य मोहनदानंदिस्य अंगदानंदिस्य कृतिका नक्षत्र साई कृतिकानंदिस्य हस्त नक्षत्र सहकुటుంబనం महिपाल गोत्रस्य वेंकटरामय्यनंदिस्य ज्येष्ठ नक्षत्र कल्याणंदिस्य पुनर्वसु नक्षत्र सहकुటుంబనం नागेश्वर गोत्रस्य हर्षानंदिस्य कृतिका नक्षत्र तेजस्वीनंदिस्य ज्येष्ठ नक्षत्र मायरानंदिस्य हस्त नक्षत्र सहकुటుంబనం बसुलेट गोत्रस्य साईनाथनंदिस्य माधवीनंदिस्य साई सोनालीनंदिस्य साई श्रीयानंदिस्य सहकुటుంబనం भारत गोत्रस्य ततन बालानंद संजय रामनंद ईश्वरनंद अच्युतानंद कार्तिकेय राजूनंद सहकुటుంబనం बसवंत ब्रह्मर्षि गोत्रस्य नागराजूनंदिस्य श्रीलतानंद शिवकुमारनंद आकांक्षानंद सहकुటుంబనం कौंडिन्य गोत्रस्य जयराम गौडनंदिस्य रानीनंदिस्य कुमारनंदिस्य निकितानंद हर्षवर्धनंदिस्य सहकुటుంబనం कौंडिन्य गोत्रस्य नरसिंह गौडनंदिस्य माधवीनंदिस्य आश्रियानंदिस्य क्रियांशनंद सहकुటుంబనం विष्णु गोत्रस्य विजयराजनंदिस्य ज्योतिराणी पुष्पनंद सहकुటుంబనం नरक गोत्रस्य वेंकटेश्वरानंदिस्य लीलानंद जय जय विश्वानंद जय जय जयविकानंद सहकुటుంబనం
परशुरामगोत्रस्य जयकुमारस्य मृगशिरनक्षत्र तदेवनस्य विजयकनक्षत्र आर्द्रानस्य ज्येष्ठनक्षत्र अधीयनस्य मकनक्षत्र सहगुणमागोत्रस्य वासुगोनस्य काव्यनस्य प्रणवीनस्य जेस्व्यनस्य सगुमन सहगुणमंजलवर्गोत्रस्य राजलिंगनस्य मीननस्य तैशनस्य अम्मुनस्य वर्षिनस्य सहगुणमार्गोत्रस्य हनुमन्तरनस्य लक्ष्मणस्य पार्थनस्य सत्यनस्य लक्ष्मणस्य ऐत्रनस्य सहगुणमान सनातनगोत्रस्य सनातनगोत्रस्य रघुचारिणास्य लावण्यनाथ दीपकनाथ पवननाथ चंद्रचारिणाथ लोकेशनाथ तरुणाथ मीनानाथ जयमानं सागुडमानं तेलुगुनाथगोत्रस्य वेंकटरेड्डिनाथ मनोजनाथ विनय रेड्डिनाथ विकास रेड्डिनाथ सागुडमानं कुनुगुनाथगोत्रस्य कोटेश्वरनाथ शेषकुमारनाथ वेंकटसाईनाथ हर्षितानाथ सागुडमानं कुनुगुनाथगोत्रस्य कोटेश्वरनाथ शेषकुमारनाथ वेंकटसाईनाथ हर्षितानन्दस्य सहगुणमानं वैद्यनाथस्य अन्तरकुमारनाथस्य जाह्नवीनाथस्य अंपत्कुमारनाथस्य प्रियङ्कानाथस्य बेबीनाथस्य अश्विनक्षत्र ताराबाईनाथ सहगुणमानं गार्वेगोत्रस्य अंज्यराणीनाथस्य रवीनाथस्य भास्करनाथस्य सहगुणमानं अरवल्लिगोत्रस्य मुरळी मनोहरानाथस्य प्रेमनाथनाथस्य नवीनाथस्य कीर्तिनाथ समर्थनाथस्य विख्यातनाथस्य सहगुणमानं पेंड्लगुलगोत्रस्य अनूपनाथस्य प्रियङ्कानाथस्य सहगुणमानं जानकुलगोत्रस्य रामुलुनाथस्य राणीनाथस्य सहगुणमानं मौद्गल्यगोत्रस्य शेषगिरिरामस्य ज्योतिनाथस्य भामतीनाथस्य सहगुणमानं वसिष्ठगोत्रस्य वेंकटरामकृष्णनाथस्य जानकीनाथस्य रामनाथस्य शशिनाथस्य रेवणस्य प्रियानाथस्य सहगुणमानं कौशलगोत्रस्य संदीपभजनाथस्य सोनियाभजनाथस्य मंजरीभजनाथस्य सहगुणमानं शिवगोत्रस्य तुलसीभवनाथस्य लक्ष्मीभवनाथस्य नरेशभवनाथस्य सुरेखानाथस्य गीतनाथस्य संगीतनाथस्य नक्षत्रः सान्वीनाथस्य सहगुणमानं मरीधरगोत्रस्य सन्निधरनक्षत्रस्य सहगुणमानं गौतमगोत्रस्य आनन्दरामनाथस्य इंदिरा देवीनाथ आदित्यनाथ लक्ष्मी अलेखनाथ सहगुणमानं निधनगोत्रस्य ईश्वररामनाथ सत्यवतीनाथ कांजीनाथ नीतिकुमारनाथ निधि श्रीराम सहगुणमानं कौंडण्यगोत्रस्य पारिजातनाथस्य वेंकटेशनाथस्य मंजुनाथस्य लक्ष्मी प्रसन्ननाथ सहगुणमानं बैडिपालगोत्रस्य यादीनाथ दत्तप्रियानाथ रिहितानाथ रेखनाथ सहगुणमानं मार्कण्डेयगोत्रस्य वीर वेंकटवर प्रसन्नाथ नागजगदीश्वरनाथ लावण्य सत्यवतीनाथ चरणाथ ऋत्विकानाथ सहगुणमानं विप्रशक्तगोत्रस्य मुरळीमोहननाथस्य सोमेश्वरनाथस्य दारमन्दनाथस्य आरोहीनाथस्य सहगुणमानं मिथुनगोत्रस्य श्यामप्रसन्नाथ देविकानाथ एवी SRK देवनाथ संजयनाथ सहगुणमानं विप्लगोत्रस्य किशनरानाथ सुधीरकुमारनाथ सहगुणमानं विप्लगोत्रस्य नाग वेंकट संगीतनाथ मौलिकानाथ ज्ञानचंद्रनाथ वेंकटरामनाथ श्यामनाथ सहगुणमानं नागेंद्र महर्षि गोत्रस्य रंजितकुमारनाथ निशा मणिजन निशा रेणुकानाथ धीरनाथ निशा ध्रुवनाथ निशा गौतमनाथ निशा कुडुमानं रामणगोत्रस्य अंशविक्रम निशा मलयनाथ निशा नागमन्नाथ निशा सहगुणमानं पटमनेन्द्रगोत्रस्य सुब्बारनाथ निशा वेंकटरमणनाथ स्वप्रसन्नाथ स्वातिनाथ सौरतेजनाथ सुधारनाथ नाय ये वैष्णवीनाथ सहगुणमानं गोत्रस्य फणिलानाथ सौजन्याथ वेंकट नाग रितेशनाथ सहगुणमानं भारतगोत्रस्य फणिलानाथ तेजनाथ वेंकट श्रीकायनाथ सहगुणमानं भारतगोत्रस्य राजशेखरानाथ अष्टधर साम्यधरनाथ अभिधरनाथ सहगुणमानं चंद्रेश्वरगोत्रस्य रमेश निशसाक्षरनाथ निशसुष्मनाथ रमणेशनाथ सहगुणमानं पुनगशिलगोत्रस्य महेशनाथ लावण्य साईकृष्णनाथ लक्ष्मण सहगुणमानं जानगोत्रस्य रवीन्द्रनाथ विजय रश्मिनाथ रक्षितानाथ सरस्वतीनाथ सहगुणमानं मिथुनगोत्रस्य बालराजनाथ रजितानाथ रक्षितानाथ गायत्रीनाथ सहगुणमानं सुवर्णगोत्रस्य किरणकुमारनाथ चंद्रनाथ वर्षितनाथ दिनेशनाथ सहगुणमानं सुवर्णगोत्रस्य किरणकुमारनाथ संजयनाथ वर्षितनाथ विनीतनाथस्य सहगुणमानं महमूदगोत्रस्य संदीपकुमारनाथ प्रियङ्कानाथ सहगुणमानं मात्रेयगोत्रस्य वेंकटगोपालकृष्णनाथ नागपाल सच्चिदानंद सच्चिदानंद तुकाराम सहगुणमानं गार्वेगोत्रस्य रामारणस्य मोहम्मदनाथस्य सुरेश दर्शनाथ श्रीनिधीनाथ हरिश्चंद्र स्वातीनाथ मनस्विनाथ हिरण्यनाथ दिनेशनाथ सहगुणमानं वेंकटगोत्रस्य शिवप्रकाश गुप्तानाथ देवतानाथ नागेश्वरनाथ सहगुणमानं देशगोत्रस्य सिद्धिरामनाथ धनलक्ष्मणनाथ सुधीरनाथ पाटवीनाथ सहगुणमानं
पैडिपालगोत्रस्य वीरवेङ्कटसत्यनारायणस्य श्रीलक्ष्मीनाथस्य दुर्गाप्रसन्नस्य वेङ्कटतेजन सहकुटुम्बानां कौण्डिन्यगोत्रस्य मोहनगौडस्य अन्नपूर्णसायिष्ठतेन साजिनस्य चामरस्य सहकुटुम्बानां बालविगोत्रस्य सोमयस्य रूपादेवन शरण्य सहकुटुम्बानां श्री भगवद्गीता भद्रतरं प्रार्थनीयं श्री देवी कुसुमलता पूजां च करिष्यामि ध्यानम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ध्यायामि ध्यानं समर्पयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनार्थं भक्तिं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि शुद्धोदकस्नानं शुद्ध आचमनीयं समर्पयामि शुद्ध आचमनीयं समर्पयामि प्रेमार्चनः वस्त्रे समर्पयामि वस्त्रार्घ्ये पुष्पाणि समर्पयामि वस्त्रार्घ्ये पुष्पाणि समर्पयामि वस्त्रार्घ्ये पुष्पाणि समर्पयामि ह्रीमार्चनमः गन्धम् पुष्पांगरेशने इमीश्वरींद्रभूतानन्दानिह बह्वयश्रीं दिव्यश्रीचन्द्रपुष्पमर्पयामि आयनेते परायणे दौरारोहणदस्मि अदाश्चपुण्डैकान् समुद्रस्य उदायनं देवाचरणः यज्ञोवेदं परमं पवित्रं द्वापरेति सहलं प्रस्तावं आयुष्यमग्रे यज्ञोवेदमर्पयामि देवाचरणः पुष्पाणि समर्पयामि देवाचरणः पुष्पनर्पयामि देवाचरणः अक्षतान् अर्पयामि देवाचरणः परिमलपत्रपुष्पपूजां कुङ्कुमार्चनं करिष्यामि ॐ विकृत्यै नमः प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्याय नमः ॐ श्रद्धाय नमः ॐ विभूत्यै नमः ॐ श्रव्याय नमः ॐ परमात्मिकाय नमः ॐ वाचे नमः ॐ पद्माय नमः ॐ पद्माय नमः ॐ सुतये नमः ॐ स्वाहाय नमः ॐ स्वदाय नमः ॐ सुदाय नमः ॐ धन्याय नमः ॐ धन्याय नमः लक्ष्मी नमः ॐ पुष्पाय नमः ॐ विभावत्यै नमः ॐ आदित्य नमः ॐ दित्ये नमः ॐ दीप्ताय नमः ॐ वसुदाय नमः ॐ वसुदान्ये नमः ॐ कमलाय नमः ॐ कान्ताय नमः ॐ कामाक्ष्य नमः ॐ क्रोधसम्भवाय नमः ॐ अनुग्रहप्रदाय नमः ॐ बुद्धये नमः ॐ मानकाय नमः ॐ अशोकाय नमः ॐ हरिवल्लभाय नमः ॐ अमृताय नमः ॐ दीप्ताय नमः ॐ तुष्टाय नमः ॐ लोकशोकविनाशिने नमः ॐ धर्मनिलयाय नमः करुणाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्महस्ताय नमः पद्माक्षे नमः पद्मसुन्दर्ये नमः पद्मोद्भवाय नमः पद्ममुखे नमः पद्मनाभप्रियाय नमः रामाय नमः पद्ममालाधराय नमः देव्ये नमः पद्मन्ये नमः पद्मगन्धन्ये नमः कुञ्जगन्धाय नमः सुप्रसन्नाय नमः प्रसादाभिमुखाय नमः प्रभाय नमः चन्द्रवदनाय नमः इन्द्रसहोदरी नमः चतुर्भुजाय नमः कुञ्जिकाय नमः कुञ्जश्रीधराय नमः आचार्यजन्ये नमः पुष्टे नमः शिवाय नमः शिवकत्ये नमः सत्ये नमः विमलाय नमः विश्वजनन्ये नमः विश्वजनन्ये नमः विश्वजनन्ये नमः दारिद्र्यनाशिन्ये नमः ज्योतिपुष्करिण्ये नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः शिवाय नमः शिवकत्ये शुक्लमाल्याम्बराय नमः श्रिये नमः भास्करे नमः देवनिलयाय नमः देवनिलयाय नमः परारोहाय नमः यशस्विन्ये नमः वसुन्धराय नमः उदाराङ्गाय नमः वसुन्धराय नमः उदाराङ्गाय नमः हरिण्ये नमः हेममालिन्ये नमः धनधान्यगत्ये नमः
देये नमः रेणसौम्ये नमः भवेश्मगतानन्दाय नमः वरलक्ष्मी नमः वसुप्रदाय नमः हिरण्यप्राकाराय नमः समुद्रतनयाय नमः जयाय नमः मंगलादेव्यै नमः कृष्णवाक्यस्त्रस्ताय नमः नारायणसमाश्रिताय नमः दारिद्र्यदंशनाय नमः सर्वोपद्रववारिण्याय नमः नमः दुर्गाय नमः महाकाल्याय नमः ब्रह्मविष्णुशिवात्मिकाय नमः विकाराग्निसम्पन्नाय नमः भुवनेश्वर्याय नमः ओं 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 केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः वेंकटेशाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः मधुक्षिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः जातवेदशेषनवामसोमं मराठी यतो निदः तु मेदः तनः परिषदुर्गानि विश्वानावे वसुन्दरेदात्यग्निः तामग्नवन्नान्तपदाग्रन्थें वैरोचने कर्मफले चतुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सतरसि तरसि नमः यत्संवारयानभ्यो अस्मात् स्वस्तिरदुर्गानि विश्वाः ओष्ठपृथिवी बहुलान पूर्वे अवातोकायतनयायतयोः विश्वानो दुर्गः जातवेदस्य मुन्ननावा दुरितादिपरिशे अग्ने अत्युवन्माजा गुणानोकं मालं भूतमितादनूनां उतराणि तगुंसहमानमस्मिद्रौ ओं परमात्मगस्तात् तनः परिजले दुर्गानि विश्वा चावद्देवो अनिदुरिताश्चक्निः रत्नश्रमेभ्यो अध्वरेषितना च होता नव्यक्षसत्सि स्वाञ्च अग्नेधर्मं विप्रिय स्वास्मभ्यं च सौभगमाय दस्व गोभिर्दुष्टमय्यो निदत्तन्दवे इन्द्रविष्णोरनुसूचरेम नाकस्य पुष्टमहिलं वसानो वैष्णवीतिं लोक निहमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गप्रचोदयात् कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् शान्ति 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 साक्षात् दीपदर्शयामि नैवेद्यं गुरुश्री श्रीमत्ताम्बूलम् ताम्बूलं समर्पयामि कर्पूरनीराजनम्
ఇప్పుడు అది పెళ్లి కొడుకుని చేసిన తర్వాత తీసుకొస్తాం కదా పోచమ్మ కాడికి తీసుకొస్తాం కదా. ఇప్పుడు వస్తాము, మీ నెంబర్ ఇస్తే మళ్ళీ మీరు క్లోజ్ చేసేస్తాను. చేస్తే మళ్ళీ సాయంత్రం 6 వరకు తీయాలి. మరి నేను పెట్టుకోవాలంటే ఈ లోపల రావాలి, 9:30 లోపల రావాలి, అన్నింటిదంటే 11:30 లోపల రావాలి. 11:30లోపు అవ్వదండి. కాకపోతే నేనేం చేయాలి, మళ్ళీ ఓపెన్ చేయరా ఒక్కరు మరి మళ్ళీ 6 కానీ ఓపెన్ చేయాలి. అంటే ఇక్కడ బయట ఇప్పుడు కొంచెం 1 గంట దాకా ఆ గేట్ కూడా క్లోజ్ చేయాలి. 12:30 దాకా ఉంటుంది 12:30 1 దాకా. బయట పెట్టి వెళ్ళకూడదు. 11:30 కరెక్టేనండి. తీసి పెట్టేస్తాం కదా అట్లా. आप बहुत जो तेरह समुद्र में सिक्स टू 8 वరకు विष्णु प्रसादे आदो महादेव विद्महे विष्णु पत्नी धीमहि तन्नो लक्ष्मी प्रसादे आदो कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दिव्य प्रसादे आदि दान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपति బ్రహ్మాండ ఇంకో టెంపుల్ క్లోజ్ అది ఎప్పుడు ఓపెన్ గానే ఉంటుంది. అది ఇంకా స్టార్ట్ చేయలేదు కోవిడ్ అప్పటి నుంచి. ఆ రోజు అది క్లోజ్ ఉంది చాలా రోజులు. చేస్తున్నారు. వర్క్ చేస్తున్నారు అంతే, అది ఓపెన్ అక్కడ ఎవరు ఉండరు, మామూలుగా మీరు వెళ్తే అన్నం పెట్టుకోండి అంతే. అంతే ఎవరు ఉండరు పూజలు. पूजा समर्पयामि. ఓకే मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरे यत्पूजितं यादेव परिभुवनदर्शनं जावनदि षोडशोपचार पूजन मात्र समर्पयामि.